38 स्वधर्ममपि चावेक्ष्य मालिकमपि तुमर्हसि धर्मव्याधियुद्धाश्रयन्मे सत्यस्य न विधते अध्याय 2 श्लोक 38 सुखे दुःखे समे कृत्वा लाभालाभो जयाजयो ततो युद्धालयुज्यस्व नैवं पावमवाप्स्यसि अध्याय 3 श्लोक 13 यज्ञशिष्टाशना संतो पूज्यन्ते सर्वकिल्बिषैः पूज्यन्ते ते ततं पापा ये पचन्तात कारणात् अध्याय 3 श्लोक 14 अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञनात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः अध्याय 3 श्लोक 30 मयि सर्वाणि कर्माणि सन्न्यस्य धात्म चेतसा मीरासि निर्ममः भूत्वा युद्धस्व विकटज्वरः अध्याय 5 श्लोक 18 विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि सुनि चैव स्वपाके च पंडिता समदर्शिनः अध्याय 6 श्लोक 18 युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः अध्याय 2 श्लोक 37 ततो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः अध्याय 10 श्लोक 2 न मे विरुह शूरकरः प्रभं महर्षयः अहमादिदेवानां महर्षिराम च सर्वशः अध्याय 18